नमश्चण्डिकायै ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चैव शुम्भः क्रुद्धोद्ब्रवीद्वचः बलाबले पतुष्टे त्वम् मा दुर्गे गर्वमावहा अन्या सा बलमाश्रित्य युध्यसे चातिमालिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा विशन्त्यो मद्विभूतयः ततः देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनव जग्मुरेकैवासी तदाम्बिका देव्युवाच अहं विभूत्या बहुभिर्यरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिर्वाच ततः प्रववृते युद्धं देव्याशुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम् शरवर्षैषितैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमपोद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशोममुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः उक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलिलयैवो ग्रहुंकारोच्चारणादिभिः ततश्शरश्यतैर्देवीमाच्छादय तसोऽसुरः सापि तत्कुपिता देवी, तत देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेदेवी चक्रेण तामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यधावत तां देवीं दैत्यानामधिपेश्वरः तस्यापतत एपाशु खड्गं चिच्छेदचण्डिका अश्वांश्च पातयामास रथं सारथिना सह हताश्वसतदा दैत्यश्छिन्नधन् वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्यामुद्गरं निशितैः शरैः तथापि सोऽभ्यथावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनो ताडयत् तलप्रहाराभिहतो निपपातमहीतले ता स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्त्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा तेन चण्डिका नियुद्धं खेतदादैत्यश्चण्डिका च परस्परम् चक्रतुःप्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम् विकासः उत्पाट्यभ्रामयामासचिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यथावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामा सभित्वा शूलेन वक्षसि सगता सुः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां सा ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतिवापनिर्मलं चाभवन्नभः उत्पातमेघा सोल्काये प्रागासंस्ते शमं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूर्निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयं तथैवान्येन नृतुश्चाप्सरोगणाः बभुः पुण्यास्तथा वाता सुप्रभो स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये दशमः श्रीजगदम्बार्पणमस्तु